भगवान की जय। चिंतामणि पार्श्वनाथ भगवान की जय। मुनि सुव्रतनाथ भगवान की जय। ओम नमः सिद्धेभ्यः, ओम नमः सिद्धेभ्यः, ओम नमः सिद्धेभ्यः। श्री वीतरागाय नमः। ओम नमो अर्थे भगवते श्रीमते पार्थिव द्वादश गण परिवेष्टाय सुध्यानाय पवित्राय सर्वाय सर्वज्ञाय स्वयंभुवे सिद्धाय भूताय परमात्मे परम सुखाय त्रिलोके मयि व्याप्ताय अनंत संसार चक्र परिमर्दनाय अनंत दर्शनाय अनंत ज्ञानाय अनंत सुखाय अनंत वीराय त्रिलोके वसंतराय सत्य ज्ञानाय सत्य ब्राह्मणे खंडन मंडल मंडिताय प्रमुख चतुर्थ संगोपसर्ग विनाशनाय घातीकरम विनाशनाय घातीकरम विनाशनाय अपूर्वायं छिच्छेविन्दे मृत्युम अतिकामं प्रतिकामं क्रोधं सर्वोपसर्गं सर्वविघ्नं सर्वभयं सर्वराज्यभयं सर्वाग्निभयं सर्वशत्रुभयं सर्वचोरभयं सर्वदुष्टभयं सर्वमृगभयं सर्वचक्रं भयं सर्वमन्त्रं सर्वशूलरोगं सर्वक्षयरोगं सर्वकुष्ठरोगं सर्वक्रूररोगं सर्वनरमारिं सर्वगजमारिं सर्वासमारिं सर्वगोमारिं सर्वमहिषमारिं सर्वधन्यमारिं सर्ववृक्षमारिं सर्वगुलमारिं सर्वपत्रमारिं सर्वपुष्पमारिं सर्वफलमारिं सर्वराष्ट्रमारिं सर्वदेशमारिं सर्वविषमारिं सर्वेतासाग्निभयं सर्ववेदनीयं सर्वमोहनीयं सर्वकर्माष्टरं छिच्छेविन्दे। ओम सुदर्शन महाराज मंग चक्रम विक्रम तेजो शौर्य वीर्य शांति कुरु कुरु सर्वजनानंदनम सर्वभव्यानंदनम सर्वगोकुलानंदनम सर्वज्ञान नगर खेत करवन मटम पतन रोणा मुख महानंदनम सर्वलोकानंदनम सर्वदेशानंदनम सर्वयजानंदनम सर्वदुःखान खंदय दय पच पच कुट कुट शीघ्रम शीघ्रम यत् सुखं त्रिलोकेषु व्याधिवर्षं वर्जितम् अभयं क्षेमारोग्यं स्वस्तिरस्तु विधीयते। शिवमस्तु। कुलकोत धन धान्य सदासु चतुर्वास्य पूज्य मल्ली वर्धमान पुष्पन शीतलनाथ मुनि सुब्रत नैमिनाथ पार्श्वनाथ इत्येभ्यो नमः। श्री शांतिरस्तु। शिवमस्तु। जयोस्तु। नित्यमारोग्यमस्तु। सर्वेषां पुष्टिरस्तु तुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अभिवृद्धिरस्तु कुलगोत धन धान्य सदास्तु। श्री शरदम बलायु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु। ओम ह्रीं नमो संपूर्ण कल्याण मंगल रूप मोक्ष पुरुषार्थ भवतु। ओम नमो हृदय भगवते श्रीमते प्रक्षीणा सेतु स्थलसाय दिव्य तेजो मूर्ते नमः। श्री शांतिनाथाय शांति कराय सर्व पाप विनाशनाय सर्व विघ्न विनाशाय।